1,000. And Mahavishnu has 1,000 names, and we're reading each name of the Lord. It'll take about 20 minutes. Every name has a story, has a powerful significance to it. And please try to identify some names. Okay. Hare Krishna. Om Shuklam Bharadharam Vishnum Shashivarnam Chaturbhujam Prasannavadhanam Dhyayet Sarva Vignopashantaye Vyasam Vashishthanaptaram Shakteh Paurtamakalmasham Parasharatmajam Vande Shukatatam Taponidhim Vyasaya Vishnurupaya Vyasarupaya Vishnave Namo Vai Brahmanidhaye Vashishthaye Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे प्रभविष्णवे श्रीवैष्णवाय उवाच श्रुत्वा धर्मान् शेषेण पावनानि स शर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभिभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्त प्राप्नुयुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मर उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमाप्ययम् ध्यायन् स्तुवन्नमस्यं श्रीयजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतपवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरच्चैनरः सदा परमम्यो महत्तेजः परमम्यो महत्तपः परमम्यो महत्ब्रह्म परमम्यपरायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयस्यादि पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं ने शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विशिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुस्तुप् तथा देवो भगवान् देवकीसुतः अमृतां शुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुस्तुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो भानुरतिबीजम् देवकीनन्दन सृष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् श्राङ्गधन्वागधातरयुद्धस्थम् रथाङ्गपाणिरक्षोभ इति नेत्रम् त्रिसामासामगसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमनिविलसत्सैकते मुक्तिकानां मालाकृत्तासनस्थस्फटिकमणिनिभैर्मुक्तिकैर्मण्डिताङ्गः शुभ्रैरप्रेरतप्रैरुपरि विरचितैः मुक्तपीयूषवर्षैः आनन्देन पुनीयाधरिनलिलकथाशङ्खपाणिर्मुकुन्दः बोक्पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्योच्च नेत्रे कर्णावासा शिरोद्यो मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्
मेघश्यामपीठकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं शकिरीतकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलस्थोऽपि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाख्यां सहितं कृष्णमाश्रये. Om. We start the names of the Lord. Om. Vishwam Vishnurvashatkaro Bhutabhavyabhavatprabhuः Bhutakritbhutavridbhavo Bhutatma Bhutavavanaः Bhutatma Paramatma च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षेत्रयेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रदव प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महास्वनः अनाथिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राय शाश्वतकृष्णो लोहिताक्षप्रदर्शनः प्रभूतस्थिककुत्थाम पवित्रं मङ्गलं परम् ईशानप्राणतप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजापवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शन अज सर्वेश्वर सिद्ध सिद्धि सर्वाद्युरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा संविदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिषभः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः I'll just continue to read this one. लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्धंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गतिसत्तमः सुधन्वा भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्रजगदजिग अनघो विजयोजेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः गोविन्दो गोविदाम्पतिः मरीचिर्दमनो सुपर्णो भुजगोत्तमः हिरण्यनाभसुतवा पद्मनाभ प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्दाता सन्धिमान् स्थिरः अजो दुर्मशनः शास्ता विशुरात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्नि वाचस्पतिरुरारथीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संभ्रमर्थनः अह संवर्तको वह्निरनिलोधरनीधरः सुप्रसाद प्रसन्नात्मा विश्वदित् विश्वभुक् विभुः सत्कर्ता सत्कुतः साधु जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्ट पृच्छिचिः सिद्धार्थ सिद्ध संकल्प सिद्धितः सिद्धिसाधनः वृषा हि वृषभो विष्णु वृषपर्वा वृषोधरः वर्तनो वर्तमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः
ओजस्तेजोद्युतिरः प्रकाशात्मा प्रतापनः बुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुर्पवो भानुशशबिन्दुः सुरेश्वरः औषधं जगजस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगाधिकृत्युदावर्तो नैकमायुः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नरुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतितप्राणप्राणदो वासवानुजः अपांनिधिरधिष्ठानमप्रमत्र प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्थारनस्थारः शूरः शौर्यजनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महद्भिर्तो वृत्तात्मा महाक्षोकर्णध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् संमितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परदि परमस्पष्टः सुष्ठः पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणद प्रणवपृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावनस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षामः क्षामः समीहनः यज्ञैज्यो महीज्यष्टु क्रतुः सत्रं सतां गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुप्रदः सुमुखक्षोक्ष्मः सुघोषः सुखदः सुहृद् मनोहरोजितक्रोधो वीरभाभुर्विधारणः स्वापनः स्ववशो व्यापी नैकात्मा अनेककर्मकृत् वत्सलो वत्सरो वत्सी रत्नगर्भो धनीश्वरः धर्मभृद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत्पोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनियता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिररन्तात्मा महोधतिशयोऽन्तकः अजो महार्हस्वाधाव्योजितामित्रप्रमोदनः आनन्दो नन्दः सत्यधर्माद्रिविक्रमः महर्षिर्कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्थितसाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो कबीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितकृष्णो धृतः सङ्कर्षणोचितः वरुणो वारुणो वृक्षपुष्कराक्षो महामना भगवानन्दी वनमालीहनायुतः आदित्यो ज्योतिरादित्य सहिष्णुप्रतिसत्तमः सुदन्वाखण्डपरशुद्धारणो द्रविणप्रदः दिवस्पृक्सर्पदिव्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेषजं विशक सन्न्यासकृच्छमश्चान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदश्रेष्ठा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संसेक्षा क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विजय्यात्मा सत्कृतिश्चिन्न संशयः उदीर्णः सर्वतिश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिधर प्रद्युम्नो मितविक्रमः कालनेमिनिहावीर शौरिशूरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः
कामदेव कामपाल कामीकान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायजो महाविद्यो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोत्रारणप्रियः पूर्णपूर्णयता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तित्थगरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कुति सत्ता सद्भूति सप्तरायणः शूरसेनो यदुश्रेष्ठ सन्निवाससुयामुनः भूता वासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दुप्तो दुर्धरोधापरार्जितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिः एको नैकसवक्कं किं यत् यत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशीरजलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेधजोधन्य सत्यमेधाधराधरः तेजो वृषोद्युतिरः सर्वषष्ठभुताम्बरः प्रगृहो निग्रहो व्यग्रो नैकशृङ्गो गदाकृचः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गलोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दर सुन्दो रत्ननाभः सुलोचनः तर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभः सर्वभागीश्वरीश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदकुण्डरकुण्डप्रद्युम्नः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिच्छत्रुतापनः निक्रोधोदुम्बरो स्वास्तज्जानूराद्यनिषूदनः सहस्राक्षी सप्तजिह्वः सप्तेदा सप्तवाहः अमूर्तिरनुगोचिन्त्यो भयकृद्भयनाशनः अनुबृहत्तुशस्तूलो गुणगुणो महान् अदृतस्वदृतस्वास्तप्राक्वंशो वंशवर्धनः भारविर्गतितो योगी योगीशः सर्वकामदः आश्रमशमनः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विका सत्य सत्यधर्मपरायणः अभिप्राय प्रियाहोरः प्रियकृत्प्रीतिवर्तनः विहाय सगतिर्ज्योतिः सुरचित्तभुविक्तुः रविविरोचनः सूर्यः सवितारविलोचनः अनन्तहुतभुक्पोक्ता सुखदोनैकतो व्रजः अनिर्विण्णः सदामर्षि लोकादिस्थानमद्भुतः सनात्सनातनतमः कपिलः कपिरव्ययः स्वस्तिद स्वस्ति कुत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोदकुण्डली चक्रे विक्रमयोजितशासनः शब्दादिगशब्दसः शिशिरः शर्वरीकरः अक्रूरप्पेशलो दक्षो दक्षिणः क्षमिलाम्बरः विद्वुत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्योर्भयापहः चतुरशो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वगः सप्तताचार प्राणतप्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्ववितेकात्मा जन्म मृत्युचरार्थिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभृत्यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नादि एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा शिटीशपापनाशनः शङ्खभृन्नन्दकी चक्री श्राङ्गदन्वागधाधरः रथाङ्गपाणिरक्ष्योभः सर्वप्रहरणायतः श्रीसर्वप्रहरणायत ॐ नम इति वनमालिकदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽपि वनमालिकदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽपि वनमालिकदीशाङ्गी शङ्की चक्री च नन्दकी
श्रीमान् नारायणो विष्णुर्वासुदेवोऽपि रक्षतु श्रीवासुदेवोऽपि रक्षतु ॐ नम इति. We move to one important verse, which is by Mata Parvati to Shiva. Parvati is asking, Kenopayena nakuna Vishnur nama sahasrakam patyate pandite nityam shotrum ichhamyaham prabho. Ishvara uvacha. Shiva said, Shri Rama Rama Rameti Rame Rame Manorame Sahasranama Tattulyam Rama Nama Varanane. Shri Rama Rama Rameti Rame Rame Manorame Sahasranama Tattulyam Rama Nama Varanane. Shri Rama Rama Rameti Rame Rame Manorame Sahasranama Tattulyam Rama Nama Varanane. Shri Rama Nama Varanano Om Namayate. Sarvam Shri Krishna Arpanamstu. Om Tat Sat. Thank you, everyone. Thank you so much, Radhika. Wonderful, wonderful to hear again after such a long time. Anything you'd like to share? Thank you for having me. This was a surprise. We're doing this after a really long time, and it takes me back to my days in South London. It is so auspicious to listen to the Vishnu Sahasranam more than to read it or to chant it. It's very, very auspicious to listen to it, to listen to the names of the Lord. So thank you everyone for listening, and happy Ekadashi. Thank you. Thank you very much. Any questions, any comments? Okay, we can stop there. Just to say, Nabi Prabhu, I got three of my ladies yes, yoga well class done. to share it, to say, listen to Radhika. She's got a beautiful voice. Thank you very much after such a long time. Well done. Haribo. Thank you. Thank you, Mataji. Wonderful. Thank you, everybody. Happy Ekadashi. Jai Shri Krishna. Hare Shri Krishna. Jai Shri Krishna. Thank you, Radhika. Yes, thank you so much, Radhika. Amazing. Thank you so much. Thank you. Hare Krishna. Hare Bol, Hare Krishna.